श्रीमद् वाल्मीकि रामायणं युद्धकाण्डं त्रयोदशशततमः सर्गः। सतुतेन तदा क्रोधात् काकुत्स्थेनादितो भृशं रावणसमरश्लाघी महाक्रोधमुपागमत्। सदीप्तनयनो अमर्षात् चापमुद्यम्य वीर्यवान् अभ्यर्थयत् सुसंक्रुद्धो राघवं परमाहवे। बाणधारा सदृशैस्तु सतो यदैवाम् इवाम्बरात् राघवं रावणो बाणैस्तटाकामिव पूरयन्। पूरितशरजालेन धनुर्मुक्तेन संयुगे महागिरिरिवा कम्प्यः काकुत्स्थो न प्रकम्पते। सशरैक्षरजालानि वारयन् समरे स्थितः गभस्तीनिव सूर्यस्य प्रतिजग्राह वीर्यवान्। ततशरसहस्राणि क्षिप्रहस्तो निशाचरः निजघानो रसि क्रुद्धो राघवस्य महात्मनः। सशोणित समादिग्धः समरे लक्ष्मणाग्रजः दृष्टफुल्ल इवारण्ये सुमहान् कशु सुमहान् किशुक द्रुमः। शरभिघात संरद्धः सोऽभिजग्राह सायकान् काकुत्स्थ सुमहातेज युगान्तादित्य वर्चसः। ततोऽन्योन्यं सुसंरब्धो तावुभौ राम रावणौ शरान्धकारे समरे नोपलक्ष्ययतां। तदा ततः क्रोधसमाविष्टो रामो दशरथात्मजः उवाच रावणं वीरः प्रहस्य परुषं वचः। मम भार्या जनस्थानात् अज्ञानात् राक्षसाधम कृता ते विवशा यस्मात् तस्मात् त्वं नासि वीर्यवान्। मया विरहितां दीनां वर्तमाना महावने वैदेहीं प्रसभं कृत्वा शूरोऽहमिति मन्यसे। स्त्रीषु शूरविनाथासु परदाराभिमर्शनं कृत्वा का पुरुषं कर्म शूरोऽहमिति मन्यसे। भिन्नमर्यादनिर्लज्ज चारित्रेष्वनवस्थितः दर्पान् मृत्युमुपादाय शूरोऽहमिति मन्यसे। शूरेण धनदभ्रात्रा बलैः समुदितेन च श्लाघनीयं महत्कर्म यशस्यं च कृतं त्वया। उत्सेकेनाभिपन्नस्य गर्हितस्याहितस्य च कर्मणः प्राप्नुहीदानीं तस्याद्य सुमहत्फलम्। शूरोऽहमिति चात्मानम् अवगच्छसि दुर्मते। नैव लज्जास्ति ते सीतां चोरवत्यपकर्षतः। यदि मत् सन्निधौ सीता धर्षिता स्यात् त्वया बलात् त्वया बलात्। भ्रातरं तु करं पश्येस्तदा मत्सायकैर्हित् हतः। दिष्ट्यासि मम मन्दाश्चक्षुर्विषयमागतः। अद्य त्वां सायकैस्तीक्ष्णैः नयामि यमसाधनम्। अद्य ते मच्छरैश्चिन्नं शरोज्ज्वलितकुण्डलं क्रव्यादाव्यपकर्षन्तु विकीर्णं रणपांसुषु। निपत्यो रसि गृध्रास्ते क्षितौ क्षिप्तस्य रावण पिबन्तु रुधिरं तर्षात् बाणाशल्यान्तरोत्थितम्। अद्य बाणभिन्नस्य गतासोः पतितस्य ते कर्षन् त्वन्त्राणि पतगा गरुत्मन्त इवोरगान्। इत्येवं स महान् वीरो रामः शत्रुनिबर्हणः। राक्षसेन्द्रं समीपस्थं शरवर्षैरव
अवाकिरत् बभूवद्विगुणं वीर्यं बलं हर्षश्च संयुगे रामस्यास्त्रबलं चैव शत्रोर्निधनकाङ्क्षिणां प्रादुर्बभूवुरस्त्राणि सर्वाणि निधि विदितात्मनः प्रहर्षा च मा तेजा शीघ्रहस्ततरो भवत् शुभान्ये नेतानि चिह्नानि विज्ञायात्मगतानि च सह भूय एवादयद्रामो एवार्धयद्रामो रावणं राक्षसान्तकृत रावणं राक्षसान्तकृत् हरीणां च चाश्मनिकरैः शरवर्षैश्च राघवान् हन्यमानो दशग्रीवो विघूर्णहृदयोऽभवत् यदा च शस्त्रं नारेभे न चकर्ष शरासनं नास्य प्रत्यकरोद्वीर्यं विक्लवेनान्तरात्मना क्षिप्ताशाशुशरास्त्येन शस्त्राणि विविधानि च मरणार्थाय वर्तन्ते मृत्युकालोऽभ्यवर्तत सूतस्तु रतने तास्य तदवस्थं निरीक्ष्यतं शनैर्युद्धाद संभ्रांतो रतं तस्यापवाहयत् रतं च तस्यात जवेन सारथि निवार्य भीमं जलदस्वनं तदा जगाम भीत्या समरान् महीपतिं निरस्तति वीर्यं पतितं समीक्ष्य इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे त्र्यधिकशततमः सर्गः।